ओम नमो भगवते वासुदेवाय। दशमस्कंधः अथ द्वितीयोऽध्यायः। श्रीशुक उवाच। प्रलम्बबकचाणूर तृणावर्तमहासनैः मुष्टिकारिष्टद्विविधपूतनाकेशिधेनुकैः अन्यैश्चासुरभूपालैर् बाणभौमादिभिर्युतः यदूनां कदनं चक्रे बलिमागधसंश्रयः। ते पीडितानि विविशुः कुरु पञ्चालकेकयान् साल्वान् विदर्भान्निषधान् विदेहान् कोसलानपि एके तमनुरुन्धानां ज्ञातयः पर्युपासते। हतेषु षट्सु बालेषु देवक्या औग्रसेनिना। सप्तमो वैष्णवं धाम यमनन्तं प्रचक्षते गर्भो बभूव देवक्या हर्षशोकविवर्धनः। भगवानपि विश्वात्मा विदित्वा कंसजं भयं यदूनां निजनाथानां योगमायां समादिशत्। गच्छ देवि व्रजं भद्रे गोपगोभिरलङ्कृतं रोहिणी वसुदेवस्य भार्यास्ते नन्दगोकुले अन्याश्च कंससंविघ्ना विवरेषु वसन्तिः। देवक्या जठरे गर्भं शेषाख्यं धाम मामकं तत्सन्निकृष्य रोहिण्या उदरे सन्निवेशय। अथाहमंसभागेन देवक्याः पुत्रतां शुभे प्राप्स्यामि त्वं यशोदायां नन्दपत्न्यां भविष्यसि। अर्चिष्यन्ति मनुष्यास्त्वां सर्वकामवरेश्वरीं धूपोपहारबलिभिः सर्वकामवरप्रदाम्। नामधेयानि कुर्वन्ति स्थानानि च नरा भुवि दुर्गेति भद्रकालीति विजया वैष्णवीति च। कुमुदा चण्डिका कृष्णा माधवी कन्यकेति च। माया नारायणी सानि शारदेत्यम्बिकेति च। गर्भसङ्कर्षणात्तं वै प्राहुः सङ्कर्षणं भुवि रामेति लोकरमणात् बलं बलवदुच्छ्रयात्। सन्दिष्टैवं भगवता तथेत्योमिति तद्वचः। प्रतिगृह्य परिक्रम्य गां गता तत्तथाकरोत्। गर्भे प्रणीते देवक्या रोहिणीं योगनिद्रया अहो विस्रंसितो गर्भ इति पौरा विचुक्रुषुः। भगवानपि विश्वात्मा भक्तानामभयङ्करः आविवेशांसभागेन मन आनकदुन्दुभेः। स बिभ्रत्पौरुषं धाम भ्राजमानो यथा रविः दुरासदोति दुर्धर्षो भूतानां सम्बभूवः। ततो जगन्मङ्गलमच्युतांशं समाहितं शूरसुतेन देवी दधार सर्वात्मकमात्मभूतं काष्ठा यथानन्दकरं मनस्तः। सा देवकी सर्वजगन्निवास निवासभूता नितरां नरेजे भोजेन्द्रगेहेऽग्निशिखेऽवरुद्धा सरस्वती ज्ञानखले यथा सती।
तां वीक्ष कंसः प्रभयाजितान्तरां विरोचयन्तीं भवनं शुचिस्मिताम् आहै समे प्राणहरो हरिर्गुहां ध्रुवं श्रितो यन्न पुरेयमीदृशि किमाद्य तस्मिन् करणीयमासु मे यदर्थतन्त्रो न विहन्ति विक्रमम् स्त्रियाः स्वसुर्गुरु मत्यावधोयम् यशः श्रियं हन्त्यनुकालमायुः स एष जीवन् खलु सम्परेतो वर्ते तयोऽत्यन्तनृशंसितेन देहे मृते तं मनुजाः सपन्ति गन्ता तमोन्धं तनुमानिनो ध्रुवम् इति घोरतमाद्भावात् सन्निवृत्तः स्वयं प्रभुः आस्ते प्रतीक्षंस्तज्जन्म हरेर्वैरानुबन्धकृत् आसीनः संविसंस्तिष्ठन् भुञ्जानः पर्यटन् महीं चिन्तयानो हृषीकेशमपश्यत्तन्मयं जगत् ब्रह्मा भवश्च तत्रैत्य मुनिभिर्नारदादिभिः देवैः सानुचरैः साकं गिर्भिर्वृषणमैडयन् सत्यव्रतं सत्यपरं त्रिसत्यं सत्यस्य योनिं निहितं च सत्ये सत्यस्य सत्यमृतसत्यनेत्रं सत्यात्मकं त्वां शरणं प्रपन्नाः एकायनोऽसौ द्विफलास्त्रिमूलश्चतुरसः पञ्चविधः षडात्मा सप्तत्वगष्टविटपो नवाक्षो दशच्छदि द्विखगोह्यादिवृक्षः त्वमेक एवास्य सतः प्रसूतिस्त्वं सन्निधानं त्वमनुग्रहश्च त्वन्मायया संवृतचेतसस्त्वां पश्यन्ति नानानविपश्चितो ये बिभर्षि रूपाण्यवबोधयात्मा क्षेमाय लोकस्य चराचरस्य सत्त्वोपपन्नानि सुखावहानि सतामभद्राणि मुहुः खलानाम् त्वय्यम्बुजाक्षाखिलसत्त्वधाम्नि समाधिनावेशितचेतसैके त्वत्पादपोतेन महत्कृतेन कुर्वन्ति गोवत्सपदं भवाब्धिम् स्वयं समुत्तीर्य सुदुस्तरं द्युमन् भवार्णवं भीममदभ्रसौहृदाः भवत्पदाम्भोरुहनावमत्र ते निधाय याताः सदनुग्रहो भवान्
येन्नीरविन्दाक्ष विमुक्तमानिनस्त्वय्यस्तभावादविशुद्धबुद्धयः आरुह्य कृच्छ्रेण परं पदं ततः पतन्त्यधोनादृतयूष्मदङ्घ्रयः तथा न ते माधवतावकाः क्वचित् भ्रश्यन्ति मार्गात् त्वयि बद्धसौहृदाः त्वयाभिगुप्ता विचरन्ति निर्भया विनायकानीकपमूर्धसुप्रभो स त्वं विशुद्धं श्रयते भवान् स्थितौ शरीरिणां श्रेय उपायनं वपुः वेदक्रियायोगतपः समाधिभिस्तवार्हणं येन जनः समीहते स त्वं न चेद्धातरिदं निजं भवेत् विज्ञानमज्ञानभिदापमार्जनम् गुणप्रकाशैरनुमीयते भवान् प्रकाशते यस्य च येन वा गुणः न नामरूपे गुणजन्मकर्मभिर्निरूपितव्ये तव तस्य साक्षिणः मनोवचोभ्यामनुमेयवर्त्मनो देवक्रियायां प्रतियन्त्यथापि हि शृण्वन् गृणन् संस्मरयश्च चिन्तयन् नामानि रूपाणि च मङ्गलानि ते क्रियासु यस्त्वच्चरणारविन्दयो रावेष्टचेता न भवाय कल्पते दिष्ट्या हरेष्या भवतः पदो भुवो भारोपनीतास्तव जन्मनेशितुः दिष्ट्याङ्कितां त्वत्पदकैः सुशोभनैर्द्रक्ष्यामगां द्यां च तवानुकम्पिताम् न ते भवस्येष भवस्य कारणं विना विनोदं बत तर्कयामहे भवो निरोधः स्थितिराप्यवेद्यया कृतायतस्त्वय्यभयाश्रयात्मनि मत्स्यास्वकच्छपनृसिंहवराहंस राजन्यविप्रविबुधेषु कृतावतारः त्वं पासि नास्त्रिभुवनं च यथाधुनेश भारं भुवो हरयदूतमवन्दनं ते दिष्ट्याम्बते कोक्षिगतः परः पुमा नंसेन साक्षात् भगवान् भवायनः मा भूद्भयं भोजपतेर्मुमूर्षोर्
गोप्ताय दूनां भवितात्मजः। श्री शुक उवाच इत्यभिष्टूय पुरुषं यदरूपमनिदं यथा ब्रह्मेशानौ पुरोधाय देवाः प्रतियुर्दिवम्। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कंधे पूर्वार्धे गर्भगत विष्णोर्ब्रह्मादिकृतस्तुतिर्नाम द्वितीयोऽध्यायः। श्रीकृष्णार्पणमस्तु।